इस कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान। ज्ञानोदय तीर्थ क्षेत्र की जो बात की तो कई बच्चों ने सबने, ज्ञानोदय तीर्थ क्षेत्र तो वैसे ही अंतरराष्ट्रीय क्षेत्र सुता ही है। और जब से मुनि सुब्रतनाथ भगवान आए हैं, पहला संसार का तीर्थ क्षेत्र है जो प्रतिष्ठा के पहले ही महा अतिशयकारी बन गया। जय हो। प्रतिष्ठा के पहले हर क्षेत्र प्रतिष्ठा होती है, प्रतिष्ठा के बाद फिर वर्षों निकलते हैं, फिर अतिशय बनता है। ज्ञानोदय की अभी प्रतिष्ठा हुई नहीं है और संसार का सबसे बड़ा अतिशयकारी तीर्थ क्षेत्र इस समय ज्ञानोदय तीर्थ है। संसार का कह रहा हूं अतिशय में, क्योंकि सबसे बड़ी ऊर्जा और शक्तिमान भूगर्भ से प्राप्त मुनि सुब्रतनाथ भगवान ज्ञानोदय तीर्थ क्षेत्र नारेली में विराजमान। आज संसार की जितनी भी मूर्तियां हैं, सभी मूर्तियों से शक्तिमान, ऊर्जावान, अतिशयकारी मूर्ति इस समय ज्ञानोदय तीर्थ क्षेत्र में विराजमान है। और जब संसार की सबसे बड़ी अतिशयकारी एनर्जी वाली मूर्ति है और उस मूर्ति की तुम सेवा करते हो, तो इसे यानी इतना कि संसार की सारी मूर्तियों की सेवा करना और ज्ञानोदय की एक मुनि सुब्रतनाथ की सेवा करना बराबर है। जय हो। संसार में जितनी मूर्तियां हैं सबकी सेवा एक तरफ निकाल लीजिए और ज्ञानोदय की अकेली मूर्ति की सेवा, सारी मूर्तियों पर अभिषेक करना संसार में और ज्ञानोदय तीर्थ क्षेत्र की मूर्ति का अभिषेक, सारे तीर्थ क्षेत्रों की शांति धारा करना और ज्ञानोदय तीर्थ क्षेत्र के मुनि सुब्रतनाथ भगवान की शांति धारा करना, ये कितना बड़ा महान अतिशय। यानी सबसे ज्यादा ताकत एनर्जी उसके पास है। सारे तीर्थों की मूर्ति की शांति धारा कर ली, सारे तीर्थों, और एक शांति धारा मुनि सुब्रतनाथ ज्ञानोदय तीर्थ क्षेत्र नारेली अजमेर की तो वो उसकी बराबर की ताकत रखती है, बल्कि उससे भी कई गुनी ताकत रखती है। 24 जून और 25 जून दिन रविवार, शनिवार रविवार, भगवान विघ्नहर मुनिशतनाथ जो कि भूगर्भ से प्रकटित हुए हैं चिन्ह सहित, ऐसे भूगर्भ से प्रकटित मुनिशतनाथ भगवान पर 2000 दिन पूरे हो रहे हैं, तो वह होगा महामंगल अभिषेक। महाअतिशयकारी मुनिशतनाथ भगवान के 2000 दिन पूरे होने पर आप सबके लिए महामांगलिक अवसर, शुभ अवसर, आपका पुण्य बुला रहा है, आपका सौभाग्य बुला रहा है। ज्ञानोदय आए और समस्त 51 जिन प्रतिमा जो भूगर्भ से प्रकटित हुई, समस्त जिन प्रतिमाओं पर अभिषेक करने का, शांति धारा करने का सौभाग्य आपको प्राप्त होगा। जिन्हें भी सौभाग्य लेना है, हमारे मोबाइल के नंबर से पर 9928091110 पर कॉल करके आप अपनी कमरा बुक करा लें, अपनी शांति धारा बुक करा लें। जिन्हें भी करना हो, ये सौभाग्य आपके लिए आया है। 24 जून और 25 जून शनिवार और रविवार विशेष अवसर आपके जीवन में। भगवान मुनिशतनाथ को समोसरण में यहाँ विराजमान हुए भूगर्भ से प्रकटित परम पूज्य व्यापक श्रमण श्री सुधा सागर जी महाराज के आशीर्वाद से और उनके सत्संग सानिध्य में यहाँ पर ऐसे विघ्नहर मुनिशतनाथ भगवान के 2000 दिन पूर्ण होने पर महामहोत्सव करने जा रहा है ज्ञान परिवार। आप सबको सादर आमंत्रित करता है, आप सबके सौभाग्य को आमंत्रित करता है। आए और समस्त 51 जिन प्रतिमा पर अभिषेक करें, शांति धारा करें, अपने आप को पुण्यवान बनाएं। ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं शं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां ध्रीं ध्रीं द्रावय द्रावय नमोरुते भगवते श्रीमते पवित्र तलजन चित्ते सा तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्मार्तान् जनान् सर्वान् सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति सा। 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 ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ओम रम सुगंधित बप्पु विशेषण श्री मुनिशतनाथ जिनेन्द्राय नमः। जलेन स्नप्यामिति स्वाहा। ओम ह्रम श्वेत रहित विशेषण श्री मुनिशतनाथ जिनेन्द्राय नमः। जलेन स्नप्यामिति स्वाहा। ओम ह्रम मलमूत्र रहित विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम हित मित बचन सहित विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम अतुल बल विशेषण श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम श्वेत रक्त विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम कवलाहार रहित विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम संपूर्ण कला विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम नख केश वृद्धि रहित विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम अपलक दृष्टि विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम छाया रहित विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम सर्वभाषा विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम नति भाव विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम दिशा निर्मलता विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम निर्मल आकाश विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम सर्व ऋतु फल विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम निर्मल भूमि विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम स्वर्ण कमल विशेषण मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम सुगंधित पवन विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम जय धुनि विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम गंधोदक वृष्टि विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम कंटक भूरहित विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम पंच आश्चर्य विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम धर्म चक्र विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम अष्ट मंगल विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम अशोक वृक्ष विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम सिंहासन विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम भामंडल विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम छततत विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम चतुष्षष्टि चामर विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम पुष्प वृष्टि विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम दुंदुभि विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम दिव्य धुनि विशेषण जिनेन्द्राय नमः। ओम ह्रम अनंत दर्शन विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम अनंत सुख विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम अनंत बल विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम अवधि ज्ञान बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम मन प्रज्ञान बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम केवल ज्ञान बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम बीज बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम कोष्ठ बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम पदानुषण बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम सभिन्न संसोतत्व बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम दूरघणत्व बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम दूरदर्शित्व बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम दूरस्मृत्व बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम दस पूर्वित्व बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम चतुर्दश पूर्वित्व बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम अष्टांग महानिमित्त बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम प्रज्ञा स्मृत्व बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम प्रत्येक बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम वादित्व बुद्धि रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम अणिमा विज्ञ रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम महिमा विज्ञ रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम लघुमा विज्ञ रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम गरिमा विज्ञ रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम प्राप्ति विज्ञ रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम प्राक्कम विज्ञ रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम ईसत्व विज्ञ रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम वसित्व विज्ञ रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम प्रतिघात विज्ञ रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम अंतर ध्यान विज्ञ रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम काम रूप विज्ञ रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम नमस्थल गामी चाणक्य रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम जल चाण क्रिया रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम जंघा चाण क्रिया रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम फल पुष्प चाण क्रिया रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम अग्नि धूम चाण क्रिया रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम मेघ धारा चाण क्रिया रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम तंतु चाण क्रिया रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम ज्योतिष चाण क्रिया रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम मरुत चाण क्रिया रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम ओग तपा रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। ओम ह्रम दीप तपा रिद्धिक श्री मुनिस्नाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रम तप तप स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम महातप स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम घोर तप स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम घोर पराक्रम तप स्मृस्ना जिनेन्द्राय नमः। ओम अघोर ब्रह्मचर्य तप स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम त्रियोग बल स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम आमोसिस स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम शैलसिस स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम जल्लसिद्ध स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम मल्लसिद्ध स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम विप्रसिद्ध स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम सर्वसिद्ध स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम मुख निर्विसिद्ध स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम दृष्टि निर्विसिद्ध स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम आसी विसिद्ध स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम दृष्टि विसिद्ध स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम क्षीर श्राव सिद्ध स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम मधु श्राव सिद्ध स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम अमृत श्राव सिद्ध स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम सर्पि श्राव सिद्ध स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम अक्षिण महान सिद्ध स्मृस्ना जिनेन्द्राय नमः। ओम ह्रम अक्षिण महालय रिद्धियुक्त स्मृस्ना जिनेन्द्राय नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते। ओम ह्रीं क्रों मम पापम खंडय खंडय जय जय दय दय पच पच पाचय पाचय। ओम नमो रम झम झीं छीं हम शा जम बम रा या शा छाम छीं छूम छे छई छौम चोम छोम छम छा छीं ह्रां ह्रीं ह्रूं ह्रे ह्रौ ह्रों ह्रों ह्रं रा द्रां द्रीं द्रावय द्रावय नमो रते भगवते श्रीमते ठाट अस्माकं परम पूज्य संत श्रोमणि आचार्य श्रेष्ठ गुरुवर्षि विद्यासागर जी महामनिंद्र आरोग्यार्थम समस्तादिवान समस्त प्रकार के रोगनार्थम शीघ्र स्वास्थ्य लाभार्थम भारतवर्ष में जितने आचार्य मुनि आर्का छुल्लक छुल्लिका संघ है समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु पुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणवस्तु सहायुष्माकं कार्यसिद्धार्थम सर्वगुणार्थम श्रीमद् भगवत हर सर्वक परमेष्टि परम पवित्राय नमो श्रावक श्रेष्ठ श्रीमान सुभाष जी सरोज रेणु अंजलि आरती आरव कुमम कमल देवा सान्वी आदित्य सोनीपत निवासना समस्त परिवार मंगल कामना शुभकामना श्रावक श्रेष्ठ श्रीमान इंद्र कुमार जी उमा जी तरुण जी ऋतु जी दानव जी मालवी नगर जयपुर निवास समस्त परिवार श्रेष्ठ स्वतंत्र जी ज्योति जी शुभ जी हर्षिता जी अर्जय जी सागर निवासना समस्त श्रेष्ठ ऋषभ जैन रेखा जैन रितेश जैन निकिता जैन धर्मेश जैन वीरम जैन फूलभाई जैन गंज बाशोदा निवासना समस्त परिवार के लिए मंगलवार समस्त परिवार के स्वास्थ्य लाभ की विशेष मंगल कामना गंज बाशोदा परिवार के लिए मुनीष जी रागिनी जी यति जी मोक्ष जी एकता जी जैन कोटा निवासना समस्त परिवार से बालचंद जी रमेश जी उषा जी मोहित जी राजलक्ष्मी जी बंसी जी रूही जी जैन समस्त परिवार सूरत निवासना श्रेष्ठी वैभव जी विराट जी विभू जी कहल जिला मैनपुरी निवासना समस्त परिवार के लिए मंगल कामना और शुभकामना श्रेया जैन रजत जैन सुख शांति समृद्धि गर्भस्थिति मंगल कामना दिल्ली निवासना पोद्दार पुनीत जी जैन बनारस आरोग्यार्थम शीघ्र स्वास्थ्य समस्त प्रकार के रोग निवारण पोद्दार पुनीत जी के लिए स्वास्थ्य बनारस वाले की स्वास्थ्य विशेष मंगल कामना सम्यक बाकलीवाल एग्जाम में सफलता के लिए मंगल कामना शुभकामना चंद्रकांता जी जैन पत्नी सागरमल जी जैन जिला बांसवाड़ा अर्थुना निवासना नेमचंद जी जैन पुष्पा जी लभम जी लेखना जी नीरज जी समस्त परिवार दिल्ली निवास राकेश जी बबीता जी श्रेयांश जी समस्त परिवार कोशिकला मथुरा निवासना दीक्षा जैन दीपा जैन सरिता जैन दुलीचंद जी जैन दमोह निवासना समस्त परिवार सुलोचना जैन पवन कुमार जैन रश्मि जैन गौर झामर सागर निवासना सुनील कुमार जैन श्रीमती रजनी जैन सन्नी जैन वैभव जैन सौम्य जैन रोनित जैन समस्त परिवार पुणे महाराष्ट्र निवास रीना देवी जी पत्नी दिलीप कुमार जी जैन झुमरी दले कोडरमा निवासना नेमचंद जी पुष्पा जी ईना जी राजव जी अरुषि जी बिनी जी नीरजा जी अंकुश जी लेखना जी नीरज जी लाभम जी समस्त परिवार दिल्ली निवासना उपस्थित समस्त श्रावण श्री शांति भट्टारक पाद प्रसाद सद्धर्म श्री बलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म सशिष्य परस्वर्ग प्रसन्तुना ओम वृषवाद श्री वर्धमान पर्यंता चतुर्विंशति अरंत भगवंता सर्वज्ञ परमंगल नाम दिया समस्त शांति और परिवारी मित्र च सिद्धिं तन्वन्तु सद्धर्म कार्य मित्र च सिद्धिं प्रच्छन्तुना ओम नमोरते भगवते श्रीमते श्रीमत्पासितंकराय श्रीमद् रत्नातरूपाय दिव्य तेजमूर्तये प्रभा मंडल मंडिताय द्वादश गण सतानन चतुष्टय सहिताय समोसरण केवल ज्ञान लक्ष्य सुविता अष्टादश दोषरहिताय षट्चत्वारि गुण सहिताय परमेष्टि परम पवित्राय सम्यक ज्ञान स्वयं वे सिद्धाय बुद्धाय परमात्मने परम सुखाय। त्रैलोक्य मही व्याप्त अनंत संसार चक्र परिवर्तनानंत ज्ञान दर्शन विश्व लोक शंकराय सत्य ज्ञानाय ब्रह्मण भरत फणा मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर संगोप सर्ग विनाशनाय घाति कर्म शंकराय अजरा अस्माकम श्रावक श्रेष्ठी ऋषभ जी रेखा जी रितेश जी निकिता जी धर्मेश जी बीरम जी फूलभाई जी जन गंज वासोदा समस्त परिवार के लाभ की विशेष मंगल कामना शुभकामना। मुनीष जी रागनी जी यति जी मोक्ष जी एकता जी जैन कोटा निवास समस्त बालचंद जी रमेश जी उषा जी मोहित जी राजलक्ष्मी जी बंजी रूही जी जैन सूरत निवास समस्त परिवार वैभव जी विराट जी विभू जी कहल जिला मैनपुर निवासना समस्त परिवार श्रेष्ठ शिवन पोदार पुण्य जी मनारस आरोग्यार्थम शिक्षण श्रेया रजत जैन दिल्ली निवास मंगल काम शिवन कुमार जी उमा जी तरुण जी ऋतु जी अनुज जी मालवी नगर जयपुर निवासना श्रेष्ठ शिवन कमलेश जी उषा जी सोनिली जी जैन समस्त परिवार मुन्नी जी जैन कपिल जी लक्ष्मी जी सोनम जी पटनागंज रैली निवासना सोमचंद जी पुष्प जी संजीव जी स्मिता जी राजीव जी राखी जी विनीत संगीता चर जी पुलक जी सिद्धार्थ जी बाहुल जी मोनी जी खुशी जी भव्य जी समस्त लकी बुड्ढे परिवार ललितपुर निवासना सम्यक वाकली एग्जाम सफलता मंगल चंद्रकांता जी पत्नी सागरमल जी जैन अर्जुना बांसवाड़ा निवासन नेमचंद जी जैन पुष्पा जैन हीना जैन आर्जव जैन आरुषि विनीत जी नीरजा जी अंकुर जी लेखना जी नीरज जी लाभम जैन समस्त परिवार शालीमार दिल्ली निवासना राकेश बबीता श्रेयान जैन समस्त परिवार कोशिकला मथुरा निवासना दीक्षा जैन दीपा जैन सरिता जैन दुलीचंद जी जैन दमोह निवासना सुलोचना पवन कुमार रश्मि जैन समस्त परिवार गौरझामा निवासना सुनील कुमार जी श्रीमती रजनी जी सन्नी जी वैभव जी सौम्या जी रोनी जी जैन पुणे महाराष्ट्र निवास रीना देवी जी पत्नी दिलीप कुमार जी जैन कोडरमा निवासना समस्त परिवार से उपस्थित समस्त श्रावकाणां व्याधिं घ्नन्तु व्याधिं घ्नन्तु व्याधिं घ्नन्तु। श्री जगदीश सेवकानां सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमस्ते भगवते प्रक्षीणासे दोषकल्मषाय दिव्य तेजमूर्तये नमः। श्री शांतिनाथाय शांति कराय सर्वविघ्न विनाशनाय सर्वरोगपत्ति विनाशनाय सर्पर्क क्षुद्रपद्र विनाशनाय सर्वरिष्ट शांति कराय। ओम राम ह्रीं ह्रूं रवरास्य नमः। सर्वविघ्न शांतिं कुरु कुरु मस तुष्टिं कुरु कुरु मस पुष्टिं कुरु कुरु स्वाहा। यत् सुखं त्रिषु लोकेषु व्याधिवृषं वर्जितम् अभ्यंचयारोग्यस्य श्रेयस्तु विधेयते। श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यमारोग्यमस्तु। अस्माकं ऋषभ जैन रेखा जैन रितेश जैन निकिता जैन धर्मेश जैन वीराम जैन फुलवाई जी जैन समस्त परिवार गंज वासुदा पूरे परिवार की मंगल कामना शुभकामना। मुनीष जी रागनी जी यति जी मोक्ष जी एकता जैन कोटा निवासना समस्त परिवार की मंगल कामना शुभकामना। बालचंद जी रमेश जी उषा जी मोहित जी लक्ष्मी जी बंजी रूही जी जैन सूरत निवासना समस्त परिवार के लिए मंगल कामना। वैभव जी विराट जी विभू जी कहल जिला मैनपुरी निवासना समस्त परिवार के लिए मंगल भावना और शुभकामना। समस्त परिवार के मंगल कामना शुभकामना। श्रेष्ठ जैन नेमचंद जी पुष्पा जी हीना जी आर्जा अर्षित विनीत जी नीरजा जी अंकुश जी लेखना जी नीरज जी लाभम जी जैन शालीमारवा दिल्ली निवास सम्यक जैन बाकली वाले एग्जाम सफलता मंगल कामना। रीना देवी पत्नी दिलीप जी जैन समस्त परिवार कोडरमा झुमरी निवासना सुनील कुमार जी श्रीमती रत्नी जैन सन्नी जैन वैभव जैन सौम्य जैन रोनी जैन पुणे महाराष्ट्र सुलोचना जी पवन कुमार जी रश्मि जी जैन गौरझामर सागर निवासना दीक्षा जैन दीपा जैन सरिता जैन दुलीचंद जैन दमोह निवासना राकेश जी बबीता जी श्रेयान जैन समस्त कोशिकुला मथुरा निवासना चंद्रकांता जी पत्नी सागरमल जी जैन अर्थुना जिला बांसवाड़ा निवासना जिनका जन्मदिन उनके लिए मंगल कामना, जिनकी विवाह वर्षगांठ उनके लिए भी बहुत बहुत मंगल भावना और शुभकामना। जिनके परिवारों को रोगी दुखी किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य लाभ की मंगल कामना। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शांति समस्त परिवार के लिए मंगल भावना और शुभकामना। पुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुल गोत्र धन्नानि सदा सन्तु सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्लीं ऐं असना विद्यानवृन्तानं रम सर्व शांतिं कुरु कुरु स्वाहा। आयुर्वल्ली विलासं सकल सुखफले दर्शल्पं धीरं वीरं सर्वे चित्कीर्तिं सिद्धिं वृद्धिं समृद्धि प्रदत्त प्रतापं कांतिं शांति समाधि वृतता जगमाम उत्तम शांतिधारा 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 संपूजकानां प्रतिपालकानामितीन्द्र समान तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञ करोतु शांति भगवत् जिनेन्द्र करोतु शांति भगवत् जिनेन्द्र। ओम ह्रीं अष्टवातार मध्ये छत्रत्रं स्थापयामि। ओम ह्रीं अष्टवते चमरदं स्थापयामि। ओम ह्रीं अभिषेकान्ते विश्वादिभिरन्तेभ्यो नरकपत्प्राप्तार्घं निर्पान्ति स्वाहा। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान।